श्रीवामनस्तोत्रम् अदितिरुवाच। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः। सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये। यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं। यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं। यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं। यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं। यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिश्चितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं। ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं। यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणं। यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत। मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत। त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः। देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः। त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् पुत्रान् मे पाहि श्रीहरे। इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुश्चालितस्तनी। अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम्। अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो। तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते। वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्या यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा। इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिः परिप्लुतः। प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव। यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः। तेषां पुत्रो धनं सम्पन्ना हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णो परमं शुभं। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः। सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये। यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं। यस्यावलोकनं चित्रं वायुपद्रववारणं
जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणं यन्मुखात् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुश्चालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्य यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्ना हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारिणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत्पद्मनिलयो ज्ञानां
दूरस्थ इति भाति यः प्रमाणातीत सद्भावं तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् उत्तरान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुश्चालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभु तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्य यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्न हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिञ्जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत्पद्मनिलयो ज्ञानां दूरस्थ इति भाति यः प्रमाणातीत सद्भावं तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् उत्तरान्मे पाहि श्रीहरे
इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षास्पृश्यालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्ना हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिश्चितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणं यन्मुखात् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षास्पृश्यालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं
कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनये स्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्ना हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिश्चितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तु स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् पुत्रान् मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुश्चालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानां दिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्य यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनये स्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्ना हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने
यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिश्चितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणं ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकं यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणं यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् उत्तरान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुश्चालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्य यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्न हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्ना सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिश्चितं नमामि यज्ञफलदं
यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम् यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् पुत्रान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षास्पृश्चालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभो तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूरि मानवाः तेषां पुत्रो धनं सम्पन्न हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णु परमं शुभं नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन तत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे तद्भक्तजनवात्सल्य शीलिने मङ्गलात्मने यस्यावताररूपाणि यर्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं वायुपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवश्चक्षुसङ्गानां कान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितं यत्पादाब्जजलक्लिन्न सेवारञ्जितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिश्चितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धानं तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम् यत्पद्मनिलयो ज्ञानां दूरस्थिति भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यः क्षत्रियो जनी तथैव उरुतो वैश्याः पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातः सूर्यस्य चक्षुषः मुखादिचन्द्राग्निश्च प्राणाद्वारो यजायत त्वमिन्द्रपवनः सोमस्त्वमीशानस्त्वमन्तकः
त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्तस्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिस्थसागराः त्वमेव जगतामीशो यन्नामास्ति परात्परः तद्रूपमखिलं तस्मान् उत्तरान्मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाश्रुश्चालितस्तनी अनुग्राह्यस्मि देवेश हरे सर्वाधिकारण अकण्टकस्त्रिय देहि मत्सुतानादिवोकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरेश्वर तवाज्ञातं किमस्तिह किं मां मोहयसि प्रभु तथापि तौ वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्न हन्तुमिच्छामि मत्सुतादित्य यतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिप्लुतः प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्व अपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भूय मानवाः तेषां पुत्रो धनं सम्पन्ना हीयन्ते कदाचन अन्ते पदमवाप्नोति यद्विष्णुः परमं शुभम्।